ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यदोन्वदायुतरच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्म प्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयदयोतरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभवावमखिलश्रुतिसारमेघम् आध्यात्मदीपम् अतितीर्ध्यतां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनाम्। मूगं करोति वाजालं पङ्कुलखयदे गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदत् तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतेर्महद्भिर्या इमा पुरो विभु निर्माय शेदे यदुमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मक सोऽलं कृषिष्ट भगवान् वचासि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ अष्टमोऽध्यायः। मैत्रेय उवाच तत्सेवनीयो बदपूरुवंशो यल्लोकपालो भगवत्प्रधानः बभूविदेहाजितकीर्तिमालां पदे पदे नूतनयस्य भीष्णं शोकं नृणां क्षुल्लसुखाय दुःखं महद्गदानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनम् उर्व्यां भगवन्तमाद्यं सङ्घर्षणं देवमकुण्ठसत्त्वं विवित्सवस्तत्त्वमतः परस्य कुमारमुख्या मुनयोऽन्वपृच्छन् स्वमेव धिष्ण्यं बहुमानयन्तं यं वासुदेवाभिददामनन्दी प्रत्यग्धृताक्षां भुजकोशमीश दुन्मीलयन्तं विबुधो यदाय स्वध्युर्न्युर्दाय त्रयः स्वजडाकलापैः उपस्पृश्यं दच्चरणोपधानं पद्मं यदर्चन्द्यखिराजकन्याः सप्रेमनाना बलिभिर्वरार्थाः मुह्यर्गृणन्तो वचसानुराग कलत्पदेनास्य कृतानि तज्ञाः किरीटसाहस्रमणिप्रवेक प्रद्योदितो धाम फणासहस्रम् प्रोक्तं किलैतद्भगवत्तमेन निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायनपारहंस्य मुख्यो विवीक्षमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेन्विताय पराशरायाद बृहस्पतेश्च प्रोवाच मह्यं स दयालुरुक्तो
मुनिपुलस्त्येन पुराणमाद्यं सोऽहं तवैतत् कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीत् यन्निद्रयामीलितदिज्ञमीलयत् अहीन्द्रतल्पेदि शयान एकः कृतक्षणस्वात्मरतौ निरीहः सोऽन्तःशरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयाणः उवास तस्मिन् सलिले पदे स्व यथा नलो दारुणिरुद्धवीर्यः चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोदीरितया स्वशक्त्या कालाख्यया साधितकर्मतन्द्रो लोकानपीतान् ददृशे स्वदेहे तस्यार्थसूक्ष्माभिविनिष्टदृष्टे अन्तर्गतोऽर्थो रजसा तन्यान् गुणेन कालानुगतेन विद्धः सूक्ष्मस्तदाभिद्यतवाभिदेशात् सपद्मकोशः सकदोदितिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालं विद्योतयन्नर्क इवात्मयोनिः तल्लोकपद्मं स एव विष्णुः प्रावीविशत् सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विदाता स्वयंभुवं यं स्म वदन्ति सोऽभूत् तस्यां स चाभूरुहकर्णिकाया अवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्य विवृत्तनेत्र चत्वारि लेभेनुदिशं मुखानि तस्मानुद्यगान्तश्वसनावकूर्ण जलोर्मिचक्रात् सलिलाद्विरूढम् उपाश्रितः कञ्जमुक्लोकतत्त्वं नानात्ममद्धा विददाति सेवकाम् एक एष योऽसावक अब्जपृष्ठ एतत् कुतो वाब्जमनन्यतप्सु अस्ति हृदस्तादिक किञ्चनैत अधिष्ठितं यत्र सतानुभाव्यं स इत्थम् उदीक्ष्य तदब्जनाळ नाडीभिरन्तर्जलमाविवेश नावर्गादस्तत्करलाननाळ नाभिं विचिन्वं स्तदविन्दनराजः तमस्य पारे विदुरात्मसर्गं विचिन्वदो भूसु महास्त्रिक्नेमिः यो देहभाजां वयमीरयाणक परीक्षिणोत्यायुरजस्य हेतिः तदो निवृत्तो प्रतिलब्धकामः स्वधिष्णमासाद्य पुनः स देवः शनैर्जितश्वासनिवृत्तचेत्तो निशीददारूढसमाधियोगः कालेन सोऽजः पुरुषायुषाभिः प्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदयेव भादम् अपश्यतापश्यत यन्न पूर्वम् मृणालगौरा यदशेषभोग पर्यङ्ग एक पुरुषं शयानं फणिता तपत्रायुधमूर्धरत्न उभिर्हदन्द्वान्दयुगान्ततो ये प्रेक्षां क्षिपन्दं हरितोपलाद्रेः सन्ध्याभ्रदीवेरुरुक्ममूर्ध्नः रत्नोदरादौषधि सौम्यमन्य वनस्रजो वेणुभुजाकृपाख्रैः आयामदो विस्तरदस्वमान देहेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणाशुकानां कृतश्रियापाश्रितवेषदेहं पुंसां स्वकामाय विविक्तमार्गै अभ्यर्चदां कामदुःखाकृपक्मं प्रदर्शयन्तं कृपया न केन्दु मयूखभिन्नाङ्गुलिचारुपत्रं मुखेन लोकार्तिहरस्मितेन परस्फुरत्तः कुण्डलमण्डितेन शोणायितेनादरबिम्बभासा प्रत्यर्हनन्दं सुनुसेन शुभ्रां कदम्ब किञ्जल्कपिशङ्गवाससां स्वलङ्कृतं मेखलया नितम्बे हारेण चानन्ददनेन वत्स श्रीवत्सवक्षस्थलवल्लभेन परार्थकेयूरमणिप्रवेकपर्यस्तदोदण्डसहस्रशाखम् अव्यक्तमूलं भुवनाङ्कृपेन्द्र महीन्द्रभोगैरदिवीतवल्शम् चराचरौको भगवन्महीन्द्रम् अहीन्द्रबन्धुं सलिलोपगूढं किरीटसाहस्य हिरण्यशृङ्ग आविर्भवत् कौस्तुभरत्नगर्भं निवीतमात्मानयं मद्रुवदश्रियां स्वकीर्तिमय्या वनमालया हरिं सूर्येन्दुवायग्व्यमगमं त्रिदागभिः परिक्रमत्प्रादनिकैरसुरासदं तर्ह्यैव तन्नाभिसरः सरोजम् आत्मानमङ्गश्वसनं वियच्च ददर्श देवो जगदो विदादा नादपरं लोकविसर्गदृष्टिः सकर्म बीजं रजसोपरक्तः प्रजासि सृक्षणीय देव दृष्ट्वा आसक्त उद्विग्सर्गाभिमुखस्तमीड्य अव्यक्तवर्त्मन्यभिवेशितात्मा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे अष्टमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द।